Namaskaram. Mama Nama Omkarkad. I have shloka from chapter number 5. Shloka number is from 6 to 10. न पिबेत्त अंगशैवाल्यतृणपर्णाविलास्तृतं सूर्यन्दुपवनष्टमभिष्टं घनं गुरु फेनिलं जन्तुस्तं प्रणं दन्तग्राह्यतिशैत्याः अनार्तवं च यदित्वमार्तवं प्रथम च यत् लुतादीनन्तु विनमुत्र विषं संशलेद. Now 8 to 10. पश्चिमोदीगा शीघ्रवः यशमलोदकाः पथ्यसमसत्ता नघो विपरीतस्तौन्त्य अन्यताः उपलस्वतालन्ता क्षेपविच्छेदेय खेदितोदकाः हिमवन्मल्लयोदता पथ्यस्तथा एवं च स्थिरा कृमिशिलीपदहृदयकण्ठशिरोगान् प्रवर्तन्ते. धन्यवाद. थैंक यू.